नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् पंचसप्ततितमः सर्गः। पम्पादर्शनम्। दिवं तु तस्यां यातायां शबर्यां स्वेन तेजसा लक्ष्मणेन सह भ्रात्रा चिन्तयामास राघवः। सचिन्तयित्वा धर्मात्मा प्रभावं तं महात्मनां हितकारिणमेकाग्रं लक्ष्मणं राघवो ब्रवीन्। दृष्टोऽयमाश्रमः सौम्य बह्वाश्चर्यकृतात्मनां विश्वस्तमृगशार्दूलः नानाविहगसेवितः। सप्तानां च समुद्राणां येषु तीर्थेषु लक्ष्मण उपस्पृष्टं च विधिवत् पितरश्चापि तर्पिताः। प्रणष्टमशुभं तत्तत् कल्याणं समुपस्थितं तेन तत्त्वेन हृष्टं मे मनो लक्ष्मण सम्प्रति। हृदये हि नरव्याघ्रं शुभं माविर्भविष्यति तदा गच्छ गमिष्यावः पम्पां तां प्रियदर्शनाम्। ऋष्यमूको गिरिर्यत्र नातिदूरे प्रकाशते यस्मिन् वसति धर्मात्मा सुग्रीवोऽंशुमतः सुतः। नित्यं वालिभयत्रस्तः चतुर्भिः सह वानरैः अभित्वरे च तं द्रष्टुं सुग्रीवं वानरर्षभं। तदधीनं हि मे सौम्य सीताया परिमार्गणम् एवं ब्रुवाणं तं धीरं रामं सौमित्रिरब्रवीत्। गच्छावस्त्वरितं तत्र ममापि त्वरते मनः आश्रमात्तु ततस्तस्माद् निष्क्रम्य स विशाम्पदिः। आजगाम ततः पम्पां लक्ष्मणेन सह प्रभुः। स ददर्श ततः पुण्याम् उदारजनसेवितां नानाद्रुमलताकीर्णां पम्पां पानीयवाहिनीं पद्मै शौकन्तिकैस्ताम्रां शुक्लां कुमुदमण्डलैः नीलां कुवलयोद्दाडैः बहुवर्णां कुदामिव स तामासाद्य वैरामः। दूरादुदकवाहिनीं मदङ्गसरसं नाम ह्रदं समवगाहत। अरविन्दोत्पलवतीं पद्मसौगन्धिकायुतां पुष्पितां रवनोपेतां बर्हिणोत्कुष्टनादितां तिलकैर्बीजपूरैः च दवै शुक्लद्रुमैस्ततां पुष्पितैकरवीरैः च पुन्नागैः च सुपुष्पितैः मालती कुन्दगुल्मैः च पण्डीरैर्निचुलैस्तथा अशोकैः सप्तपर्णैः च केतकैरतिमुक्तकैः अन्यैः च विविधैर्वृक्षैः प्रमदामिव भूषितां समीक्षमाणौ पुष्पाढ्यं सर्वतो विपुलद्रुमं कोयष्टिकैश्चार्जुनकैः शतपत्रैः च कीरकैः एतैश्चान्यैः च विहगैः नादिदं तु वनं महत्। तदो जग्मधुरव्यग्रौ राघवौ सुसमाहितौ तद्वनं चैव सरसः पश्यन्तौ शकुनैर्युतं। स ददर्श ततः पम्पां शीतवारिणीतिं शुभां प्रकृष्टनानाशकुनां पादपैरुपशोभितां सरामो विविधान् वृक्षान् सरांसि विविधानि च पश्यन् कामाभिसन्तप्तः जगाम परमं ह्रदम्। पुष्पितोपवनोपेतां सालचम्पकशोभितां षट्पदौघसमाविष्टां श्रीमतीमतुलप्रभां स्फटिकोपमतो याढ्यां श्लक्ष्णवालुकसंयुतां सतां दृष्ट्वा पुनः पम्पां पद्मसौगन्धिकैर्युताम् इत्युवाच तदा वाक्यं लक्ष्मणं सत्यविक्रमः। अस्यास्तीरे तु पूर्वोक्तः पर्वतो धातुमण्डितः ऋष्यमूक इति ख्यातः पुण्यपुष्पितपादपः।
हरेरुक्षरजो नाम्नः पुत्रस्तस्य महात्मनः अद्यास्ते तं महावीर्यः सुग्रीव इति विश्रुतः सुग्रीवमपि गच्छत्वं वानरेन्द्रं नरर्षभ इत्युवाच पुनर्वाक्यं लक्ष्मणं सत्यविक्रमं राज्यभ्रष्टेन दीनेन तस्यामासक्तचेतसा कथं मया विना शक्यं सीतां लक्ष्मण जीवितुम् इत्येवमुक्त्वा मदनाभिपीडितः स लक्ष्मणं वाक्यमनन्यचेतसं विवेश पम्पां नलिनीं मनोहरां रघुत्तमशोकविषादयन्त्रितः ततो महद्वर्त्म सुदूरसङ्क्रमः क्रमेण गत्वा प्रतिकूलधन्वनं ददर्श पम्पां शुभदर्शकाननाम् अनेकनानाविधपक्षिजालकान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे पम्पादर्शनं नाम पञ्चसप्ततितमः सर्गः। श्रीमद् वाल्मीकि रामायणे आरण्यकाण्डः सम्पूर्णः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।